सर्वेभ्यो नमो नमः। सर्वे जनाः सुखिनो भवन्तु, मा कश्चित् दुःखभाग् भवेत्। भविष्यत् भारतस्य यूट्यूब चैनल मध्ये भवतां समेषां स्वागतम्। जानीमे एव इदं यत् संस्कृत वाङ्मयस्य क्षेत्रम् अतीव विस्तृतम् इति। वेदादारभ्य शास्त्रग्रन्थपर्यन्तम् अस्य वाङ्मयस्य ज्ञानप्राप्त्युपायाः नैके वर्तन्ते। अस्तु, परं किमस्य वाङ्मयस्य प्रयोजनम् इति चेत् सन्मार्गे जीवनयापनमेव। न केवलं ग्रन्थोक्तानां विषयाणाम् अवगमनेन, अपि च तत्र चित्रितानां पात्राणां, तत्पात्राणां वचनैः, तत्पात्रव्यवहारैश्च जीवनोपयुक्ताः नैके उपदेशाः अस्मभ्यं बोधिताः वर्तन्ते। एवञ्च तस्मिन् पति रामायण महाभारते अग्रिमे भवतः इतिहासत्वेन ज्ञातयोः अनयोः पठनेन नैकान् विषयान् ज्ञातुं शक्नुमः। अतः तन्निहितान् अंशान् यथाशक्ति प्रकटयितुम् अयं प्रयत्नः विहितः। तत्रापि आदौ आदिकाव्यत्वेन गीयमानस्य श्रीमद्वाल्मीकिरामायणस्य पठने प्रतिदिनं नवांशं ज्ञातुं शक्नुमः। तत्र प्रसिद्धः अयं श्लोकः सुन्दरे सुन्दरी सीता, सुन्दरे सुन्दरी कथा, सुन्दरे सुन्दरो हनूमान्, सुन्दरे किं न सुन्दरम् इति। अत्र सुन्दरपदेन रामायणस्य सुन्दरकाण्डः विवक्षितः। किमर्थं सुन्दरकाण्डोऽयम् एतावत् प्राशस्त्यं वहति? रावणेन सीतापहरणानन्तरं रामः दुःखितः सन् ताम् अन्वेष्टुं वने चरति स्म। तदा सुग्रीवेन सह मित्रतां करोति स्म। वालिनं हत्वा सुग्रीवं राज्ये स्थापयति स्म। तस्य प्रत्युपकारमिव सुग्रीवेन आदिष्टाः वानराः सर्वेऽपि दिक्षु सीतान्वेषणाय प्रवृत्ताः। तेषु हनूमान् अन्यतमः। सः समुद्रं लङ्घयित्वा लङ्कां प्राप्य अशोकवनिकायां सीतां दृष्ट्वा तया सह संवादं विधाय रावणं प्रबोध्य पुनरागत्य रामलक्ष्मणयोः सविधे सीतावृत्तान्तं कथयति स्म। सामान्यतः पश्यामश्चेत् हनूमतः लङ्काप्राप्तिः, तत्र सीतान्वेषणं, सीतायाः दर्शनं, सीतया सह संवादः, रावणस्य बोधनं, लङ्कादहनं, पुनरागमनम् इत्येव अस्ति तत्र कथा। अस्मात् किं ज्ञायते? अर्थात् रामायणे विद्यमानेभ्यः अन्यकाण्डेभ्यः अस्य वैशिष्ट्यं किमस्ति इति यदि पृच्छेयुः तर्हि तत्र कारणमुच्यते नैकान् जीवनोपयोगिनः उपदेशान् प्राप्तुं शक्नुमः। तत्र सुन्दरकाण्डस्य प्रथमसर्गे हनूमतः समुद्रलङ्घनं वर्णितम्। सामान्यतः पश्यामश्चेत् हनूमतः प्रस्तावः, तेन अनुभूताः विघ्नाः, तेषां विघ्नानां नाशः, ततः लङ्काप्राप्तिः इत्येव सर्गे स्यात्। परं यदि सुष्ठु निरीक्षणं कुर्मः तर्हि अत्रैव अनेके विषयाः प्राप्तुं शक्याः। यदा समुद्रलङ्घनसमये समुद्रस्य वचनं श्रुत्वा मैनाकपर्वतः हनूमतः विश्रान्तये समुद्रादुत्तिष्ठति। हनूमन्तमुद्दिश्य तस्य मैनाकस्य वचनमिदं कृते च प्रतिकर्तव्यम् एष धर्मः सनातनः इति। शास्त्रे लोके च प्रत्युपकारम् उद्दिश्य उपकारः न कर्तव्यः इति स्थितिः। परं सम्यक् द्रष्टव्यमत्र मैनाकस्य वचनं कृते च प्रतिकर्तव्यम् इति कथनेन यद्यपि यः उपकारं करोति सः प्रत्युपकारं न वाञ्छेत्, तथापि यः उपकारभाक् सः नूनं काले कृतस्य उपकारस्य प्रतिकुर्यात्, स एव सनातनधर्मः इति। तदा हनूमानपि मैनाकस्य सर्वाणि वचनानि श्रुत्वा त्वरते कार्यकालो मे अहश्चापि अतिवर्तते, प्रतिज्ञा च मया दत्ता, न स्थातव्यम् इहान्तरा इति वदति। अत्रापि यदि निरीक्षणं कुर्मः तर्हि अत्यन्तं सूक्ष्मम् अंशम् एकं ज्ञातुं शक्नुमः। यदि
कश्चन एकेन यजमानेन आचार्येण ज्येष्ठेन वा एकस्यै कार्यसिद्ध्यै प्रार्थितो वा आदिष्टो वा भवेत् तर्हि सः कार्यकर्ता तस्य कार्यस्य सुसमाप्तिपर्यन्तं तस्मिन्नेव कार्ये अवधानं यच्छेत्। मध्ये प्राप्तेषु सुखदायकेष्वपि अनवसरेषु कार्येषु अवधानं न कुर्यात् इति। पुनश्च देवैः निर्दिष्टा नागमाता अनुमतः पराक्रमं ज्ञातुं मुहूर्तं विघ्नमाचरति। तत्र देवानां वचनमिदं बलमिच्छामहे ज्ञातुं भूयश्चास्य पराक्रमं त्वां विजेष्यति उपायेन विषादं वा गमिष्यति इति। अत्रापि कश्चन सूक्ष्मांशः वर्तते। कार्यसम्पादनाय प्रवृतस्य कार्यकर्तुः विघ्नम् आचरितुं नूनं केचन जनाः भवेयुः। केचित् तस्य सामर्थ्यं द्रष्टुं, केचित् तस्य दुःखमुत्पादयितुं। प्रकृते तदेव निर्दिष्टः त्वां विजेष्यति उपायेन इति। विघ्नानां नाशाय उपायाः चिन्तनीयाः इति पराक्रमयुक्तस्य आदौ निर्देशं कृत्वा कदाचित् तादृशं कर्तुम् असमर्थश्चेत् तस्य गतिः कीदृशी इति बोधयितुं विषादं वा गमिष्यति इति वचनम्। एवञ्च मनुष्यः जीवने पराक्रमम् अवलम्ब्य उपायैः विघ्नान् नाशयित्वा कार्यं सुष्ठु सम्पादयेत्। किञ्च यदा सिंहिकामपि हत्वा जातानां समेषां विघ्नानां ध्वंसं कृतवान् तदा हनुमान् सर्वैः भूतैः एवं स्तुतः, यस्य तु एतानि चत्वारि वानरेन्द्र यथा तव धृतिर्धृष्टिर्मतिर्दाक्ष्यं सकर्मसु न सीदति इति। स्पष्टतया ज्ञायते यदयमुपदेशः हनुमतः स्तुतिद्वारा अस्मभ्यं कृतः इति। निर्बाधेन कर्म साधयितुं जीवस्य धृतिः, दृष्टिः, मतिः, दाक्ष्यम् इति एतानि चत्वारि अपेक्षितानि वर्तन्ते इति भवति सः उपदेशः। व्याख्यातारः येषां गुणानां स्वरूपं सुष्ठु निरूपितवन्तः। तत्र धृतिर्नाम नियमनजननधार्ष्ट्यम् इति, दृष्टिर्नाम आयतिक्षमसूक्ष्मेक्षणम् इति, अर्थतत्त्वनिश्चयः मतिः इति, क्रियावत्त्वं च दाक्ष्यम् इति। यस्य इमानि चत्वारि तस्य कर्मसु अरिष्टानि न भवन्ति इति महान्तं कर्मसाधनोपायम् अस्मभ्यं बोधयति आदिकविः वाल्मीकिः। पश्यन्तु, प्रथमसर्गे एव एतावन्तः उपदेशाः वर्तन्ते इति चेत् सम्पूर्णेऽपि इतिहासे यदि निरीक्षणं कुर्मः तर्हि सिद्धाः भवन्तु अनुवर्तते।